तुरा वॉइस अभी दादा ऐकल्या होत्या इंजी होत्या मोबाईल वॉइस ऐकूनच होता उडने मोदी बिची क्लियर मी ती दादल्री मी एगे खल्ली भोंडिक मल्ली दड्डीते मी तीलू संबा मिनसु काना पिल्लन दीदन जोडीगन बेली चोट मनन दातनु मोर नदिनिन दीदन सेते अमेरिका सेते तेंगावीनु सेते ललिता सहस्रनाम कलाना विष्णु सहस्रनाम तेनु फुल्गन ಮೆಂತಾನೆ ಏಜ್ ಅವಿ ಮೊಡ ನದಿನಿ 14 ವರ್ಷ ನನ್ನ ನದಿನಿ 10 ವರ್ಷ ಆ ದೀದನು ಸೇಮ್ ಗನ್ ಚಪ್ಪಾಡ್ ಮೆನನ್ ಬೆಲಿ ಚೋಡ್ ಎಗಿಯ ಗನ್ ಮೆನನು माई नाव काय माई नाव अविनु एके मोड माई नाव प्रकृती दिव माई नाव प्रणदी. हॅलो अस्कितेनु आम्ही हिंद विष्णु सहस्रनामं सिंकेररिया अस्की अंगकलाना प्रकृतीन प्रणती बट आम्ही काय कलाया मना सिंकेरन जाडिया हिंद सो अस्कितेनु ऐकव प्रणतीन प्रकृती सिंकेररिया. शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विविधवक्त्राद्य पारिषद्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे. ॐ नमो विष्णवे प्रभविष्णवे. श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत. श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभं को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्. श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषः सततोऽतितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवर्णमस्यं च यजमानस्तमेव च. अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्. ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतं भवोद्भवम्. एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन रसदा. परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यःपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेवयुगक्षये. तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्. यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतले. ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुस्तुप्तता देवो भगवानेव कीसुतः. अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामहृदयन्तस्य शान्त्यर्थे विनियुज्यते. विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरः अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्.
ॐ अस्य श्री विष्णोर्दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णुं परमात्मा श्रीमान् नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकी नंदन षष्ठीति शक्तिः उद्भव शोभनो देव इति परमो मंत्रः शंख ब्रह्मनंद की चक्रीति कीलकम् शांगधन्वा गदाधर इत्यस्तं रतांगपाणि रक्षोभ्य इति नेत्रं त्रिसाम सामग सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्री विश्वरूप इति ध्यानं श्री महाविष्णुं कैङ्कर्ये रूपे श्री सहस्रनाम जपे विनियोगः अथ ध्यानं श्रीरोधन्वत् प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकानां माला क्लुप्ता सनस्तस्फटिकमणिनिर्भरमौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैः मुक्तपीयूषवर्षैः आनन्देन पुनीयाधरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्यर्मुखमपि दशनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगी गन्धर्व दैत्यैः चित्रं रम्यते तं त्रिभुवन वपुषा विश्वमेशं नमामि। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिबुद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्याङ्गं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् अधिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं शकरीतकुण्डलं सपीतवष्टं सरसीरुहेक्षणं सहारवक्षं स्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ॐ विष्णुं विष्णुर्वशत्कारो भूतभव्य भवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषस्साक्षी श्वेतज्ञो एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्तानुर्भूतधीर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूर्शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो महाप्रभुः विश्वकर्मा मनुस्वस्ता स्वविशिष्टो सविरो ध्रुवः अग्राय शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्य कुबुधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूर्गोभो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः उत्तमो दुरदृशः कृतज्ञ कृतिमातवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः
अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषकपिरमेयात्मा सर्वयोगो विनिश्चितः वसुर्वसुमनः सत्यः सत्यामान् सत्यमान् सनः अनोमुखो पुण्डरीकाक्षो विश्वकर्मा विश्वकृतिः रुधो भवशिरा बभ्रुः विश्वयोनिश्चुचिश्रवाः अमृतः शाश्वतस्तानुर्वरारोहो महात्माः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदानन्दो वेदांगो वेदवित्कविः लोकाध्यक्षासुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्दंश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनोघो विजयो जेता विश्वयोनिपुरवसुः उपेन्द्रो वामनप्रांशुर् अमोघः सुचिरोजितः अतीन्द्रः संगरः सर्गः धृतात्मा नियमो यमः वेदयो सद्योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपुर्विश्वमान् अमेयात्मा महादिदक महेवासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दः गोविन्दो गोविदाम्पतिः मरीचिदमनो हंसः सुपर्णो भुजगौतमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृतो सर्वदिक्सिंहः सन्दाता सन्धिमान् शिरः अजो दुर्मत्सनः विशुरात्मा सुरारिः गुरुर्गुरुतमो धर्मा सत्य सत्य पराक्रमा निमिषो निमिषश्रग्वी वाचस्पतिरुरोधरिः अनिर्विघ्नं श्रीमान् न्यायो नेता समीरणः सहस्रमूर्तिर्विश्वात्मा सहस्रेक्षः सहस्रपात् अवर्तनो निवृत्तात्मा समृतः सम्प्रमोदनः अहः संवर्तको वग्नि रनिलोधरनिधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जनुनारणः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धदः सिद्धिसाधनः वृषही विश्वभो विष्णुर्वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो धुर्धरो भग्नि महेन्द्रो वसुदो वसुः नैकरूपो बृहद्भ्रूपः शिबिविष्टप्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः हृदयश्रेष्ठमन्त्रश्चन्द्रं अमृतांशुर्भवो भानुर्शशबिन्दुसुरेश्वरः अनुशतं जगत्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पावनो नलः कामः कामकृत्कन्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकामयो महासनः अदृशो व्यक्तरूपश्च सहस्रजिदनन्दचित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो विषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतितः प्राणः प्राणदो वसुवानुजः अपानिधिरनस्थानम् अमृतः प्रतितस्तरः स्कन्दधरो धुर्यो
वरदो वायुवाहनः वसुदेवो बृहद्भानुर् आदिदेवो पुरन्दरः अशोकस्ताननस्तारः शूरशौर्यजनेश्वरः आनकूलस्तावर्तः पद्मी पद्मनभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत् महाहृदो विधातात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवंशमितञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः महादरो महाभागो वेगवानमिताशनः उद्भवः शोभवो देवः श्रीगर्भः परमेश्वरः कारणं करणं कर्ता विकर्ता गौनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानरो ध्रुवः पराधिः परमस्पष्टः सुष्ठः पुष्टः शुभेक्षणः रामो विरजो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणवभृतुः हिरण्यगर्भश्चज्ञो व्याप्तो व्याप्तोदोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः ऊर्ध्वसंवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुः प्रामाणं बीजमव्ययम् अर्थोऽनर्थो महोकोशः महाभोगो महाधनः अनिर्विनिर्सविस्तो बहुर्धर्मयूपो महामकः नक्षत्रनेमे नक्षत्री शमः श्यामः समीहनः यज्ञो इज्यो महेजस्य गतुः शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमान् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सहृत् मनोहरो जितक्रोधः वीरबाहुर्विराटनः स्वपानः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्शर्मक्षरम् अविज्ञाता सहस्रांशुः सुरविदाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवकृद्भवः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशरथसात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्दात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो जितमित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः हितज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षः महाशृङ्गः कृताङ्ककृत् महावराहो गोविन्दः सुषेणः कनकाङ्गतिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो द्विधः सङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वः कन्दपरशुः दरुणो दविनप्रदः दिविस्पृक् सर्वदिग्व्यासः
वाचस्पतिर्नो निजः त्रिसामः सामगस्सामः निर्वाणं भेषजं भिषक् सम्या सकृत्यमशान्तः निष्ठा शान्तिपरायणम् शुभांगं शान्तिदश्चष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संसिक्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधर श्रीशः श्रीनिवासः श्रीनिधिः श्रीनिभावनः श्रीधर श्रीकर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्महेश्वरः विजितात्मा विजयात्मा सत्कीर्तिश्चिन्म संशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः सौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्ताकृतागमः अनिर्देशवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोत्ररणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो युधश्रेष्ठः सन्निवासः सुयामनः भूतावासो वासुदेवः सर्वासुनिलयो नयः दर्पः दर्पदो दुप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एको नैकः सवः कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गः वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यः गृतशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधमेधजोदन्यः सत्यमेधाधराधरः तेजो विशुद्धिधरः सर्वषष्ठभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्याहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतित्तमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतनुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतामहः उद्भवः सुंदरः सुन्दः रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताशोऽमृतबहुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्चत्रुपातनः न्यग्रदो धुम्बरो शतश्चानुरान्दनिषूदनः सहस्राचित्तत्रिविवः सप्तैधा सप्तवाहनः अमूर्तिरनगोचिन्त्यः भयकृद्भयनाशनः
अनुर्बृहत्कृशस्तूलः गुणभिर्निर्गुणो मनः अदितस्वदितस्वाह्यः प्रागं शोभं विदर्शनः भारभृत्कथितो योगी योगी सर्वकामदः आशमश्चमनः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दन्दो दमयिता दमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियः होरः प्रियकृत्प्रीतिवर्धनः वीयः ज्योतिः सुरुचिर्हुतभग्विभुः रविर्विलोचनः सूर्यः सविता विलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो गजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति स्वस्ति दाक्षिणः। थैंक यू आज की तरह लिसन करेरिया प्रकृति इन प्रांतीय लिसन करेया। थैंक यू।